नमो नमः सुप्रभातम। सर्वदा एव अद्य अपि कालांश प्रारंभात् प्राक् संस्कृतस्य एकं ध्यानं कुर्मः। तर्हि आगच्छन्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं। स्वस्थ पिलामने आमे गत कालांशरे नवम पाठटा पढ़ी। कौन पढ़ी? नवम पाठ पढ़ी। तो से नवम पाठरू मु तुम मानक किछि प्रश्न पचारिबि। नवम पाठ आधारीकृत्य अहम किंचित् प्रश्नानि पृच्छामि। आशा भवन्तः सर्वे सठिक उत्तरं दास्यन्ति। तर्हि आगच्छन्तु। वदतु, पेटिकाया का अस्ति? पेटिकाया का अस्ति? पेटिकाया मुद्रा अस्ति। पेटिकाया मुद्रा अस्ति। इतोपि अन्यः प्रश्नः। गङ्गायां का चलति? गङ्गायां का चलति? गंगायां नौका चलति। गंगायां नौका चलति। लतायां किं विकसति? लतायां पुष्पं विकसति। लतायां पुष्पं विकसति। सभायां कः वदति? सभायां वाचकः वदति। पश्यतु अत्र। वाटिकायां कः भ्रमति? वाटिकायां कः भ्रमति? कः कः वदति? छात्रः। कः कः वदति? बालिका। कः कः? अस्तु, तुमମାନଙ୍କୁ एटा आसु नाही। तो आज आमे एठु पढ़ा स्टार्ट करवा है ना। देख मु सर्वप्रथमे पुस्तक पठनं करिष्यामि। भवन्तः सर्वे अनुगणनं कुर्वन्तु। स्पष्ट शुद्ध उच्चारणं कृत्वा पुस्तक पठन अभ्यास कुर्वन्तु। तर्हि आगच्छन्तु। पश्यतु अत्र। वाटिकायां बालः भ्रमति। वाटिकायां बालः भ्रमति। वाटिकायां कः भ्रमति? वाटिकायां कः भ्रमति? नौकायां नाविकः अस्ति। नौकायां नाविकः अस्ति। नौकायां कः अस्ति? नौकायां कः अस्ति? पुस्तिकायां बाला लिखति। पुस्तिकायां बाला लिखति। पुस्तिकायां का लिखति? पुस्तिकायां का लिखति? पाकशालायां माता पचति। पाकशालायां माता पचति। पाकशालायां का पचति? अस्तु, अद्य वयं नवमपाठः सम्पूर्णं पठिष्यामः। अस्तु, पश्यतु। नवमपाठः। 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 पश्यतु तत्र।
तत्र कस्य चित्र अस्ति? बाटिका, एकं बाटिकायां चित्रम् अस्ति। बाटिकायां कः भ्रमति? बाटिकायाम् इत्युक्ते किं वदतु? भवन्तः सर्वे जानन्ति। बाटिकायाम् इत्युक्ते के? बाटिकायाम् इत्युक्ते मातृभाषया बगीचा। शब्दार्थः बाटिकायाम् इत्युक्ते के? बाटिकायाम् इत्युक्ते बगीचा। अस्तु, तर्हि पश्यतु। बाटिकायां कः भ्रमति इत्युक्ते के? भ्रमति इत्युक्ते बुलुछि। भ्रमति इत्युक्ते के? भ्रमति इत्युक्ते बुलुछि। अस्तु, कः भ्रमति? चित्रं दृष्ट्वा वदतु। कः भ्रमति? एकः बालः भ्रमति। बाटिकायां बालः भ्रमति। बालः इत्युक्ते मातृभाषया के? बालः इत्युक्ते मातृभाषया बालकटिए। बालकटिए। इतोपि अन्य एकं चित्रं वदतु। अन्य एकं चित्रं दृष्ट्वा वदतु। नौकायां नाविकः अस्ति। गंगायां नौका चलति। गंगायां का चलति? गंगायां नौका चलति। तर्हि वदतु, नौकायां कः अस्ति? चित्रं दृष्ट्वा वदतु। नौकायां नाविकः अस्ति। नौकायाम् इत्युक्ते मातृभाषया के? नौकायाम्। डंगारे। नौकायाम् इत्युक्ते डंगारे। अस्तु, पुनः पश्यतु। नौकायां नाविकः अस्ति। नौकारे नावरीटिए अछि। नौकारे किए अछि? नौकारे नाविक बा नावरीटिए अछि। नौकायां क अस्ति? नौकायां नाविकः अस्ति। तर्हि इतोपि अन्य एकं चित्रं दृष्ट्वा वदतु। पुस्तिकायाम् इत्युक्ते मातृभाषया के? पुस्तिकायाम् इत्युक्ते मातृभाषया के? पुस्तिकायाम् इत्युक्ते खातारे। पुस्तिकायाम् इत्युक्ते खातारे।
पुस्तिकायां का लिखति? चित्रं दृष्ट्वा वदतु। बाला, बाला इत्युक्ते के? बालिकाटिये। बाला, बाला इत्युक्ते बालिकाटिये। बालिकाटिये, बाला इत्युक्ते बालिकाटिये। पुस्तिकायां का लिखति? पुस्तिकायां बाला लिखति। अस्तु, इतोपि अन्यत् चित्रं दृष्ट्वा वदतु। पाकशालायां माता पचति। पाकशालायाम् इत्युक्ते कि? रोषेई घर। पाकशालायां, पाकशालायाम् इत्युक्ते रोषेई घर। रोषेई घर। पाकशालायां का पचति? पचति इत्युक्ते के? रान्धुछन्ति। पचति इत्युक्ते पचति। पचति इत्युक्ते कि? रान्धुछन्ति। बुझिपारिल? पचति इत्युक्ते रान्धुछन्ति। अच्छा, वदतु। पाकशालायां का पचति? पाकशालायां माता पचति। पाकशालायां माता पचति। अस्य मातृभाषया अनुवादं कुर्वन्तु। रोषेई घरे मा रान्धुछन्ति। पाकशालायां माता पचति। अस्तु, अहं कतिचन प्रश्नाः पृच्छामि। भवन्तः सर्वे उत्तरं दास्यन्ति। वदतु, वाटिकायां कः भ्रमति? वाटिकायां कः भ्रमति? वाटिकायां बालः भ्रमति। नौकायां कः अस्ति? नौकायां नाविकः अस्ति। पुस्तिकायां का लिखति? पुस्तिकायां बाला लिखति। पुस्तिकायां बाला लिखति। पाकशालायां का पचति? पाकशालायां माता पचति। तर्हि आगच्छन्तु, अहं पुस्तकपठनं करिष्यामि। भवन्तः सर्वे अनुकरणं कृत्वा स्पष्ट शुद्ध उच्चारणं कृत्वा पुस्तकपठनम् अभ्यासं कुर्वन्तु। पेटिकायां मुद्रा अस्ति। पेटिकायां का अस्ति? गंगायां नौका चलति। गंगायां का चलति? लतायां पुष्पं विकसति। लतायां किं विकसति? सभायां वाचकः वदति। सभायां कः वदति? वाटिकायां बालः भ्रमति। वाटिकायां कः भ्रमति? नौकायां नाविकः अस्ति। नौकायां कः अस्ति? पुस्तिकायां बाला लिखति। पुस्तिकायां का लिखति? पाकशालायां माता पचति। पाकशालायां का पचति। अस्तु, अद्य कालांश समापितः। पुनर्मिलामः। नमो नमः।